ॐ नमो भगवते वासुदेवाय। अथ एकोनषष्टितमोऽध्यायः। राजोवाच यथा हतो भगवता भौमो येन च ताः स्त्रियः निरुद्धा ये तदा चक्ष्व विक्रमं सार्ङ्गधन्वनः। श्रीशुक उवाच इन्द्रेण हृतच्छत्रेण हृतकुण्डलबन्धुना हृतामराद्रिस्थानेन ज्ञापितो भौमचेष्टितं सभार्यो गरुडारूढः प्राग्ज्योतिषपुरं ययौ गिरिदुर्गैः शस्त्रदुर्गैर्जलाग्निनिलदुर्गमम् मुरपासायुतैर्घोरैर्दृढैः सर्वत आवृतं गदया निर्बिभेदाद्रीन् शस्त्रदुर्गाणि सायकैः चक्रेणाग्निं जलं वायुं मुरपासांस्तथासिना शङ्खनादेन यन्त्राणि हृदयानि मनस्विनां प्राकारं गदया गुरुव्या निर्बिभेदगदाधरः पाञ्चजन्यध्वनिं श्रुत्वा युगान्तासनिभीषणं मुरहशयान उत्तस्थौ दैत्यः पञ्चशिराजलात् त्रिशूलमुद्यम्य सुदुर्निरीक्षणो युगान्तसूर्यानलरोचिरुल्बणः ग्रसंस्त्रिलोकीमिव पञ्चभिर्मुखैरभ्यद्रवत्तार्क्षसुतं यथोरगः आविध्यशूलं तरसा गरुत्मते निरस्य वक्त्रैर्व्यनदत्स पञ्चभिः सरोदसी सर्वदिशोऽन्तरं महा नापूरयन्नण्डकटाहमावृणोत् तदापतद्वै त्रिशिखं गरुत्मते हरिः शराभ्यामभिनत्रिधौजसा मुखे श्रुतं चापि शरैरताडयत् तस्मै गदां सोऽपि रुषा व्यमुञ्चत तामापतन्तीं गदया गदां मृधे गदाग्रजो निर्बिभिदे सहस्रधा उद्यम्य बाहूनभिधावतो जितः शिरांसि चक्रेण जहारलीलया व्यसुः पपाताम्भसि कृत्तशीर्षो निकृत्तशृङ्गोद्रिरिवेन्द्रतेजसा तस्यात्मजाः सप्तपितुर्वधातुराः प्रतिक्रियामर्षजुषः समुद्यताः ताम्रोऽन्तरिक्षः श्रवणो विभावसुर्वसुर्नभस्वानरुणश्च सप्तमः पीठं पुरस्कृत्य च मूपतिं मृधे भौमप्रयुक्ता निरगन्धृतायुधाः प्रायुञ्जतासाद्य सरानसीन् गदाः शक्तृष्टिशूलान्यजितेरुषोल्बणाः तच्छस्त्रकूटं भगवान् स्वमार्गणैरमोघवीर्यस्तिलसश्च करतः तान् पीठमुख्याननयदयमक्षयं निकृत्तशीर्षोरुभुजाङ्घ्रिवर्मणः स्वानीकपानच्युतचक्रसायकैस्तथा निरस्तान्नरकोधरासुतः निरीक्ष्य दुर्मर्षण आस्रवन्मदैर्गजैः पयोधिप्रभवैर्निराक्रमत् दृष्ट्वा सभार्यं गरुडोपरिस्थितं सूर्योपरिष्टात् सतडिद्घनं यथा
कृष्णं स तस्मै व्यसृजच्छतघ्नीं योधाश्च सर्वे युगपत्स्म बिभ्यधुः तदभौमसैन्यं भगवान् गदाग्रजो विचित्रवाजैर्निशितैः शिलीमुखैः निकृत्तबाहुरुशिरोध्रविग्रहं चकार तर्हे वहता स्वकुञ्जरं यानि योधैः प्रयुक्तानि शस्त्रास्त्राणि कुरुद्वः हरिस्तान्यच्छिनत्तीक्ष्णैः शरैरेकैकशस्त्रिभिः ऊह्यमानः सुपर्णेन पक्षाभ्यां निघ्नता गजान् गरुत्मता हन्यमानास्तुण्डपक्षनखैर्गजाः पुरमेवाभिसन्नार्ता नरको युध्ययुध्यत दृष्ट्वा विद्रावितं सैन्यं गरुडेनार्दितं स्वकं तं भौमः प्राहरच्छक्त्या वज्रः प्रतिहतो यतः नाकम्पततया विद्धो मालाहतैव द्विपः शूलं भौमोच्युतं हन्तु मा ददे वितथोद्यमः तद्विसर्गात् पूर्वमेव नरकस्य शिरो हरिः अपाहरद्गजस्थस्य चक्रेण क्षुरनेमिना सकुण्डलं चारुकिरीटभूषणं बभौ पृथिव्यां पतितं समुज्ज्वलत् हाहेति साध्वितृषयः सुरेश्वरा माल्यैर्मुकुन्दं विकिरन्त ईडिरे ततश्च भूः कृष्णमुपेत्य कुण्डले प्रतप्तजाम्बूनदरत्नभास्वरे स वै जयन्त्या वनमालयार्पयत् प्राचेतसं छत्रमथो महामणिम् अस्तौषीदथ विश्वेशं देवी देववरार्चितं प्राञ्जलिः प्रणता राजन् भक्तिप्रवणया धिया भूमिरुवाच नमस्ते देवदेवेश शङ्खचक्रगदाधर भक्तेच्छोपात्तरूपाय परमात्मन्नमोऽस्तु ते नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये नमो भगवते तुभ्यं वासुदेवाय विष्णवे पुरुषायादिबीजाय पूर्णबोधाय ते नमः अजाय जनयित्रेस्य ब्रह्मणेऽनन्तशक्तये परावरात्मन् भूतात्मन् परमात्मन्नमोऽस्तु ते त्वं वै शिश्रिक्षुरज उत्कटं प्रभो तमो निरोधाय बिभर्षसंवृतः स्थानाय सत्वं जगतो जगत्पते कालः प्रधानं पुरुषो भवान् परः अहं पयो ज्योतिरथानिलो नभो मात्राणि देवा मन इन्द्रियाणि कर्ता महानित्यखिलं चराचरं त्वय्यद्वितीये भगवन्नयं भ्रमः तस्यात्मजोऽयं तव पादपङ्कजं भीतः प्रपन्नार्तिहरोपसादितः तत्पालयैनं कुरु हस्तपङ्कजं शिरस्य मुष्याखिलकल्मषापहं श्रीशुक उवाच
इति भूम्यार्थितो वाग्भिर्भगवान् भक्तिनम्रया दत्त्वा भयं भौमगृहं प्राविशत् सकलर्धिमत् तत्र राजन्यकन्यानां 6,000,000 भौमाहृतानां विक्रम्य राजभ्यो ददृशे हरिः तं प्रविष्टं स्त्रियो वीक्ष्य नरवीरं विमोहिताः मनसा बभ्रिरेभीष्टं पतिं दैवोपसादितं भूयात् पतिरयं मह्यं धाता तदनुमोदताम् इति सर्वाः पृथक् कृष्णे भावेन हृदयं दधुः ताः प्राहिणोद्द्वारवतीं सुमृष्टविरजोऽम्बराः नरयानैर्महाकोशान् रथास्वान् द्रविणं महत् ऐरावतकुलेभांश्च चतुर्दन्तांस्तरस्विनः पाण्डुरांश्च चतुःषष्टिं प्रेषयामास केशवः गत्वा सुरेन्द्रभवनं दत्त्वादित्यै च कुण्डले पूजितस्त्रिदशेन्द्रेण सहेन्द्राण्या च सप्रियः चोदितो भार्ययोत्पाट्य पारिजातं गरुत्मती आरोप्य सेन्द्रान् विबुधान् निर्जित्योपानयत् पुरं स्थापितः सत्यभामाया गृहोद्यानोपशोभनः अन्वगुरुभ्रमराः स्वर्गात् तद्गन्धासवलम्पटाः यया च आनम्य किरीटकोटिभिः पादौ स्पृशन्नच्युतमर्थसाधनं सिद्धार्थ एतेन विगृह्यते महान् अहो सुराणां च तमोऽधिगाढ्यताम् अथो मुहूर्त एकस्मिन् नानागारेषु ताः स्त्रियः यथोपयेमे भगवांस्तावद्रूपधरोऽव्ययः गृहेषु तासामनपाय्यतर्ककृन् निरस्तसाम्यातिशयेष्वस्थितः रेमे रमाभिर्निजकामसम्प्लुतो यथेतरो गार्हकमेधिकांश्चरन् इत्थं रमापतिमवाप्य पतिं स्त्रियस्ता ब्रह्मादयोऽपि न विदुः पदवीं यदीयां भेजुर्मुदा विरतमेधितयानुराग हासावलोकनवसङ्गमजल्पलज्जाः प्रत्युद्गमासनवरार्हणपादशौच ताम्बूलविश्रमणबीजनगन्धमाल्यैः केशप्रसारशयनस्नपनोपहार्यैर्दासीशता अपि विभोर्विदधुः स्म दास्यम्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे पारिजातहरणनरकवधो नाम 59तमोऽध्यायः।